ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 14 श्लोका 8। शतवर्षम् अथ शतवर्षम् अथ शतवर्षमथ शतवर्षमथ व्यतीत्य व्यतीत्य सः अयं सोऽयं सोऽयं शतवर्षमथ व्यतीत्य सोऽयं शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः नवकन्याः समवाप्य समवाप्य धन्यरूपाः धन्यरूपाः नवकन्याः समवाप्य धन्यरूपाः नवकन्याः समवाप्य धन्यरूपाः शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः। वनयानसमुद्यतः वनयानसमुद्यतः अपि अपि वनयानसमुद्यतोऽपि वनयानसमुद्यतोऽपि कान्ता कान्ता वनयानसमुद्यतोऽपि कान्ता वनयानसमुद्यतोऽपि कान्ता हितकृत् हितकृत् त्वज्जनन उत्सुकः त्वज्जनन उत्सुकः त्वज्जननोत्सुकः त्वज्जननोत्सुकः न्यवात्सीत् न्यवात्सीत् त्वज्जनन उत्सुको न्यवात्सीत् त्वज्जननोत्सुको न्यवात्सीत् हितकृत् त्वज्जननोत्सुको न्यवात्सीत् हितकृत् त्वज्जननोत्सुको न्यवात्सीत्। वनयानसमुद्यतोऽपि कान्ताहितकृत् त्वज्जननोत्सुको न्यवात्सीत् वनयानसमुद्यतोऽपि कान्ताहितकृत् त्वज्जननोत्सुको न्यवात्सीत्। शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः। वनयानसमुद्यतोऽपि कान्ता हितकृत् त्वज्जननोत्सुको न्यवात्सीत् वनयानसमुद्यतोऽपि कान्ता हितकृत् त्वज्जननोत्सुको न्यवात्सीत्। शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत् त्वज्जननोत्सुको न्यवात्सीत्। शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत् त्वज्जननोत्सुको न्यवात्सीत्। शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत् त्वज्जननोत्सुको न्यवात्सीत्। शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयान्यसमुद्यतोऽपि कान्ता हितकृत् त्वज्जननोत्सुको न्यवात्सीत्।